श्रीशैलेशदियापात्रन्धि भक्त्यादिगुणार्णवं मितीन्द्रप्रणं वन्देरं व्यजामातरं मुनिं यो नित्यमच्युतपदाम्बुजयुग्मरुक्मव्यामोहतस्तदितराणि तृणाय मेने अस्मद्गुरोर्भगवतोऽस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये श्रीमते रामानुजाय नमः अस्मद्गुरुपरम्परायै नमो नमः सम्यक् न्यायकलापेन महता भारतेन च उपब्रह्मितवेदाय नमो व्यासाय विष्णवे भगवद्रामानुज विरचिते वेदान्तसारे प्रथमाध्याये प्रथमे पादे द्वितीयम् अधिकरणं जन्माद्यधिकरणं इदमपि अधिकरणं सूत्र एकसूत्रात्मकम् एवं जन्मादि अस्य यतः इति त्रिपदात्मकम् इदं सूत्रम् अथातो ब्रह्मजिज्ञासा इत्यत्र अतएव हेतोः पूर्वकाण्डस्य कर्मज्ञानस्य क्षयिष्णुत्वात् अथवा अल्पत्वात् अस्थिरत्वात् ज्ञानस्य ब्रह्मज्ञानस्य अनन्तत्वात् स्थिरत्वादपि हेतोः ब्रह्मजिज्ञासा ब्रह्मज्ञानप्राप्त्यर्थं जिज्ञासा विधेया इत्युक्तम् अतएव तत्र विधिः इत्येवं रूपेणापि दर्शितं तदर्थं प्रोवाच इत्याकारकं यद्वाक्यं वर्तते तत्र विद्यमानं लिट्लकारमपि विधिलिङ्लकाररूपेण छन्दसि लुङ् लङ् लिटः इत्याकारकसूत्रानुगुणत्वेन रूपेण अर्थानुसन्धानमपि अस्मत्कृते कारितम् एवञ्च ब्रह्मजिज्ञासा विधेया कार्या तर्हि तद्ब्रह्म किं किं तद्ब्रह्म लक्षणेन निर्देष्टुं शक्यं तर्हि किं तस्य लक्षणम् इति चेत् तद्ब्रह्म यद्वर्तते तस्मादेव जन्मस्थितिलयाः भवन्ति अतः जन्मादीयतः अस्य जगतः जन्मादि यतः भवति तत् ब्रह्म जन्म आदि येषां तज्जन्मादि जन्मस्थितिलयः इत्यर्थः अस्य इति चेत् प्रपञ्चस्य चिरचिदात्मकस्य अस्य चिरस्थिर त्रसरूपेण विद्यमानस्य अस्य प्रपञ्चस्य जन्मस्थितिलयः यतः तद्ब्रह्म इत्येवं रूपेण सूत्रानुसन्धानपुरस्सरम् अस्मत्कृते ब्रह्मलक्षणम् अनुगृह्णाति भगवान् व्यासः तत् व्याख्यानं कुर्वन्ति अत्र वेदान्तसारे अस्य विचित्र चिदचिन्मिश्रस्य व्यवस्थित सुखदुःखोपभोगस्य जगतः जन्मस्थितिलयाः यतः तद्ब्रह्म इति प्रतिपादयति श्रुतिः इत्यर्थः श्रुतिः यतः अस्य जन्मादि भवति तत् ब्रह्म इति प्रतिपादयति तर्हि श्रुतिवाक्यं किं यतो वा इमानि भूतानि जायन्ते येन जातानि जीवन्ति यत्प्रयन्त्यभिसंविशन्ति तद्ब्रह्म तद्विजिज्ञासस्व तद्ब्रह्मेति इत्येवं रूपेणापि आयाति नाम
श्रुतौ यस्मात् जन्मस्थिति लयाः भवन्ति तत् ब्रह्मा इत्युक्तम्। अतः तदेव ब्रह्मतत्वस्य लक्षणं स्वरूपम्। अस्य प्रपञ्चस्य इत्युक्तं खलु, तर्हि अयं प्रपञ्चः कीदृशः तदपि दर्शयति। अस्य नाम जगतः, कीदृशस्य जगतः? विचित्र चिदचिन्मिश्रस्य जगतः। मिश्रः, मिश्रम् इदं जगत्, चिदचिद्भ्यां मिश्रम्। वयं सर्वेपि चिद्रूपेण विद्यमानाः जीवाः, एवञ्च अचिद्रूपेण विद्यमानाः अचेतनाः। एताभ्यां चेतनाचेतनाभ्यां विशिष्टम् इदं जगत्। जगति अन्यत् किमपि नास्ति, चित् अथवा अचित्। एतयोः द्वयोः अपि नियामकः सः ईश्वरः। अतः प्रपञ्चः भगवान् इति चेत् चिदचिदीश्वरः, प्रपञ्चः इति चेत् सः चिदचिन्मिश्रः। चिदि अपि वैचित्र्यम्, अचिदि अपि वैचित्र्यम्। अतः विचित्रचिदचिन्मिश्रः इत्येवं रूपेण वदति। चित्पदार्थाः ज्ञानी जीवाः, तेऽपि भिन्नभिन्नाः, केचन मनुष्यरूपेण, केचन देवरूपेण, केचन तिर्यग्रूपेण, केचन जन्तुरूपेण, कृमिकीटादिरूपेणापि वर्तन्ते। एवञ्च तरुगुल्मादिरूपेण, पाषाणादिरूपेण च विभिन्नरूपेण अचेतनपदार्थाः अपि वर्तन्ते। अतः चेतनरूपेणापि वैचित्र्यम्, अचेतनरूपेणापि विचित्रता। अतः विचित्रचिदचिन्मिश्रः अयं प्रपञ्चः, विचित्रचिदचिन्मिश्रस्य अस्य जगतः। एतेषां चिरचिद्रूपेण विद्यमानानां पदार्थानां, जगति विद्यमानानां किमर्थम् एवं रूपेण अवस्थानम्? अहमथ किमर्थम् एवं रूपेण अस्मि? इन्द्रः किमर्थं तद्रूपेण वर्तते? कश्चन व्याघ्रविशेषः किमर्थं तद्रूपेण वर्तते? अपरः चेतनः एकः श्वानरूपेण किमर्थमस्ति? अन्यः सरीसृपरूपेण वर्तते? अन्ये केचन अचेतनरूपेणैव वर्तन्ते, अचेतनप्रायाः वर्तन्ते। तरुगुल्मादयः एकरीत्या भवन्ति, पाषाणादयः अन्यरीत्या भवन्ति, स्तम्भादयः अन्यरीत्या भवन्ति। तेषां सर्वेषां कृते सुखभोगः अथवा दुःखभोगः भवति। अतः तदपि दर्शयति यत् व्यवस्थितसुखदुःखभोगस्य, सुखदुःख उपभोगस्य जगतः। मत्कृते किमपि एतादृशं सुखं भोक्तव्यम्, एतादृशं दुःखं भोक्तव्यं, तदर्थमेव मदीया स्थितिः एतादृशी। इन्द्रस्य तादृशसुखभोगार्थं तादृशी स्थितिः, अपरः चक्रवर्तिनः स्थितिः अन्यादृशी। व्याघ्रस्य कृते एवं रूपेण, पाषाणस्य कृते तु सर्वथा अचेतनरूपेण अवस्थानं, बहुभ्यः कालेभ्यः एवमेव वर्तते, अग्रेपि बहुकालपर्यन्तं एवमेव अवस्थानम्। तत्सर्वं स्वकीयं सुखं वा दुःखं वा उपभोक्तुम् एवं रूपेण, चिद्रूपेण, अचिद्रूपेण च, चिदि अपि विचित्ररूपेण, अचिदि अपि विचित्ररूपेण च अवतिष्ठन्ते। अतः इदम् अवस्थानं सुखदुःख उपभोगार्थं वर्तते। यद्यपि एषः चेतनः जीवः, ज्ञानस्वरूपः, तथापि स्वकीय अनाद्यविद्यासञ्चितसुखदुःख उपभोगार्थं भगवदनुगृहीतेन शरीरेण अवस्थितः सन्
अस्मिन् जगतीतले भवति। अतः अयं प्रपञ्चः चिदचिन्मिश्रः एवं विचित्र सुख दुःख उपभोगः प्रपञ्चः उपभोगः उपभोगस्य जगतः तादृशस्य अस्य जगतः सृष्टिस्थितिलयाः यस्मात् चित्र विचित्र रूपेण विद्यमानानां चेतनानामपि सृष्टिं परमपुरुषः नियमयति स्थितिमपि नियमयति एवं तेषां लयमपि नियमयति सृष्टिस्थितिलयानां कारणत्वं यस्माद् भवति सृष्टिस्थितिलयाः तत् ब्रह्म तदेवोक्तं श्रुतोऽपि अतः भवति इति तत् ब्रह्म इति श्रुतिः प्रतिपादयति कुत्र तद्वाक्यं यतो वा इमानि भूतानि जायन्ते इमानि भूतानि इति भूतशब्देन सर्वेषां ग्रहणं सम्पूर्णस्य प्रपञ्चस्य चिदचिन्मिश्रस्य ग्रहणम् इमानि भूतानि यस्मात् कारणात् भवन्ति यतः यच्छब्दः तदुपरि तसिल् प्रत्ययः पञ्चम्यन्तः यस्मात् कारणात् पञ्चमी हेतौ अतः यस्मात् कारणात् भवति एवं येन जा उत्पत्तिस्तु अभूत् उत्पन्नानाञ्च एतेषां भूतानां जीवनं येन कारणेन भवति येन कारणेन एतेषां भूतानां जातानि भूतानि जातानि भूतानि जीवन्ति जीवनं कुर्वन्ति नाम यस्मात् इदं निखिलं जगत् परिरक्षितं भवति इत्यर्थः यः जीवनं ददाति जीवनस्य पथप्रदर्शनं करोति स एव खलु जनकः अथवा माता वा अतः यस्मात् कारणात् अस्य प्रपञ्चस्य जीवनम् एवं यतो वा यत्प्रयन्त्यभिसंविशन्ति यत्कारणं प्रकर्षेण यन्ति प्रकर्षेण अन्ततो गत्वा सर्वं सुखदुःखादिकं भुक्त्वा अनेकजन्मादिकमस्ति चेत् तत्सर्वमपि प्राप्य तेषु सर्वेष्वपि सत्तासु सर्वास्वपि जन्मसु सर्वमपि उपभुज्य तत्र जन्म जन्मनि अपि निखिलम् उपभुज्य अन्ततो गत्वा सर्वेपि अभीतः तमेव यन्ति यत् प्रयन्ति अभि संविशन्ति सम्यक् विषप्रवेशे प्रवेशं कुर्वन्ति लयं प्राप्नुवन्ति यत् कारणम् अभिमुखीकृत्य प्रकर्षेण यन्ति अन्ततो गत्वा सर्वतो मुखेन तमेव प्राप्तुम् ईहन्ते प्राप्नुवन्ति च अभिसंविशन्ति तत् ब्रह्म यतः येन यत् यतः जन्म येन जीवनं यत् लयं यान्ति तत् ब्रह्म इत्येवं रूपेण श्रुतिः निगदति तत् विजिज्ञासस्व तत् किं भवेत् इत्येवं रूपेण तद्विषये एव त्वं स्वीयां जिज्ञासाम् अभिवर्धस्व तद्विषये एव विचारं विमर्शादिकं कुरुष्व तस्य फलरूपेण इदम् इत्येवं रूपेण यत् ज्ञायते तदेव ब्रह्म आदिमस्तरे अस्य पुस्तकस्य किं कारणं पत्राणि इत्येव भवति पत्राणां कृते किं कारणं पत्राणां कृते सस्यं किमपि सस्यविशेषादिकं तत्कृते किं कारणं बीजं तद्बीजं कस्मादभूत्
एवं रूपेण अंततो गत्वा जिज्ञासां कृत्वा अंततो गत्वा गच्छति चेत् तत्र कश्चन योग्यः अस्य कारणभूतः तत्कृते अवगतो भवति स एव परिपूर्णस्य प्रपञ्चस्यापि कारणभूतो भवति नाम तस्मादेव अयं प्रपञ्चः एव समुत्पन्नः इत्येवं रूपेण स्पष्टप्रतिपत्यादिकं भवति तदेव ब्रह्म तद्विजिज्ञासस्व तद्ब्रह्मेति इति श्रुतिः प्रतिपादयति इत्यर्थः सूत्रेण सह अन्वयं करोति सूत्रे यतः इति हेतौ पञ्चमी पश्यतु स्पष्टयन्ति यतः इति तत्र तसिल् प्रत्ययान्तम् अव्ययम् यतः इत्यस्ति पञ्चमी विभक्तिः जनिस्थितिलयानां साधारणत्वात् यतः यस्मात् कारणात् जनीः इति चेत् उत्पत्तिः स्थितिः नाम रक्षणम् एवं लयः नाम विनाशः एतेषां त्रयाणामपि साधारणं कारणं हेतौ पञ्चमी कारणं यद्वर्तते तत् इत्यर्थः तत्र अतः यच्छब्दः प्रयुक्तः जनिहेतुत्वञ्च निमित्तोपादानरूपं विवक्षितम् जनिहेतुः इत्युक्तम् उत्पत्तिकारणम् इत्यर्थः उत्पत्तेः कारणं तु कीदृशं कारणं विवक्षितम् यत् निमित्तोपादानं कारणं यत् तत् इत्यर्थः यत् जगतः हेतुः तत् ब्रह्म नाम जगतः उत्पत्तिहेतुः इत्यर्थः उत्पत्तिहेतुः इति चेत् कारणम् इत्यर्थः कीदृशं कारणं जगदुत्पत्तिकारणम् इति चेत् जगदुत्पत्तिकारणं जगदवयवाः यथा पटस्य अस्य उत्पत्तिकारणं किम् इति चेत् पटस्य अवयवाः तन्तवः एवं प्रपञ्चस्य उत्पत्तिः इति चेत् कोऽर्थः नगरस्य उत्पत्तिः इति चेत् नगरस्य अवयवरूपेण विद्यमानाः मार्गाः भवनानि इत्यादीनि भवन्ति चेत् तेन नगरं सृष्टं भवति एवमेव खलु भवति यत् एतादृशं कारणं न अत्र विवक्षितम् अत्र तु निमित्तम् उपादानञ्च कारणं यत् तत् नाम स्वयमेव निमित्तं स्वयमेव उपादानञ्च भवति तत् अत्र हेतुत्वेन रूपेण विवक्षितम् इत्यर्थः तत्तादृशहेतुः एव ब्रह्म भवति नाम परमपुरुषः स्वयमेव चेतनाचेतनरूपप्रपञ्चः अभवत् अतः जगत्कृते निमित्तोपादानं कारणं तत् स्वयमेव निमित्तं स्वयमेव उपादानञ्च नाम स्वयमेव बहु अभवत् स्वयमेव चेतनाचेतनरूपेण अभवत् प्रपञ्चरूपेण अभवत् स्वयमेव भवामि इत्येवं रूपेण सङ्कल्पमपि सः अकरोत् एवं स्वयमेव भूत्वा बहु भूत्वा स्वयमेव सर्वस्यापि नियमनमपि करोति अतः निमित्तोपादानञ्च कारणं यत् तत् एव अत्र विवक्षितम् अतः निमित्तोपादानरूपं जनिहेतुत्वं विवक्षितम् यतः इति हि श्रुतिः यतः यतो वा इमानि भूतानि इत्यत्र यतः इति श्रुतिः इह उभयविषया कथमिति चेत् यतो वा इमानि इति प्रसिद्धवन्निर्देशात् इह उभयविषया कथं प्रसिद्धेश्च
उभय विषय विषयत्वात् सदैव सौम्येलमग्रासीदेकमेवा द्वितीयम् तदैक्षत बहुस्यां प्रजायेति तत्तेजो सृजता। तत्तेजो सृजता यतः इति प्रयोगः अस्ति श्रुतौ तत् निमित्तोपादानम् इति उभयकारणविषयम् इति कथं ज्ञायते यस्मा यतः इति निमित्तत्वे पञ्चमी हेतौ हेतुत्वं विवक्षितं कीदृशहेतुः इति चेत् निमित्तम् उपादानञ्च हेतुः इत्यभूत् कथं किये उभयं भवितुमर्हति यत् तदानीं वक्ति यतः इति प्रसिद्धवन्निर्देशात् यस्मात् पश्यन्तु एतादृशं परं ब्रह्म एतादृशम् एकं वर्तते तत्तस्मात् इदं भवति एवञ्च यस्माच्च इदं सर्वं भवति इति यन्निर्दिष्टं पूर्वम् अवगतञ्च तद्विषये एव यत् तत् इत्येवं रूपेण प्रयोगः भवति सर्वनाम्ना प्रयोगः कदा भवति पूर्वम् अवगते विषये एषः नरसिंहप्रियः इति अवगतिः भवति चेत् सः नरसिंहप्रियः एतत् करोति सः नरसिंहप्रियः अन्यत् करोति इत्येवं रूपेण उच्यते तदानीं सर्वनाम्ना उपपादनमेव प्रसिद्धस्यैव खलु उपपादनं भवति अत्र श्रुतिः यतः इति वदति यतः इति चेत् किमपि पूर्वं प्रसिद्धं तमेव उद्दिश्य यतः इदं भवति उत्पद्यते इत्येवं रूपेण वदति तदानीं यस्य प्रसिद्धिः एव निमित्तोपादानत्वेन रूपेण वर्तते तमेव उद्दिश्य तत्कृते एव जगद्धेतुत्वम् उपपादयति अत्र जगद्धेतुत्वम् अस्मत्कृते उपपादयति अतः प्रसिद्धवन्निर्देशादेव हेतोः उभयविषयत्वम् अत्र ज्ञायते प्रसिद्धिः कुत्र अस्ति यत् सदैव सौम्येदमग्र आसीत् एकमेवाद्वितीयं हे एतत् अग्रे हे सौम्य एतत् अग्रे सदैव आसीत् सच्छब्दवाच्यमेव आसीत् एकमेव आसीत् अग्रे आसीत् एकमेव आसीत् इतोपि स्पष्टयति अद्वितीयमासीत् द्वितीयरहितम् एकमेव आसीत् द्वितीयरहितम् एकमेव सर्वाग्रे आसीत् इत्युक्त्या तेन सह अन्यस्य उपस्थितेः सम्भवः अपि नास्ति तत्तादृशम् एकमेव अग्रे यत् आसीत् अद्वितीयं तत् ऐक्षत सङ्कल्पमकुरुत इच्छापूर्वकसङ्कल्पः किमिति सङ्कल्पः बहुस्यां प्रजायेति अहमेव बहुस्यां बहु भवेयम् इत्येवं रूपेण सङ्कल्पं करोति अहं बहु भवामि यत् स्वस्यैव खलु विस्तारः पत्रस्यैव विस्तारः पुस्तकं तन्तूनामेव विस्तारः पटः एकव्यवस्थितव्यवस्थया विस्तारो भवति चेत् वस्त्रं भवति अन्यथा छिन्नं भिन्नं वा अन्यादृशं वा केवलं तन्तुसमुदयरूपं वा भवति तद्वस्त्रशब्देन उच्यमानं न भवति यदा तन्तवः ओतप्रोतरूपेण व्यवस्थिताः भवन्ति
तदानीं वस्त्रमयुः इति भवति। तदेव किञ्चित् वर्णरञ्जितादिना व्यवस्थितं भवति चेत् तदानीं तदेव वस्त्रं किञ्चित् महिमायुक्तं भवति। एवमेव खलु प्रपञ्चः अपि एतादृशः एव। अत्र तन्तूनां व्यवस्थितव्यवस्थितया स्थितिं कारयति कश्चित् अपरः चेतनः कुविन्दः। अत्र तु अग्रे अन्यः कोऽपि नासीत्, सः एकाकी आसीत्, अद्वितीयः आसीत्। सः स्वयं सङ्कल्पं करोति अहमेव बहु भवेयम् इति, बहुस्यां प्रजायेय इति। तत्र यत् प्रसिद्धं स्वकीयं बहुभवन सृष्टिः इत्येवं रूपेण विद्यमानं तदेव अत्र वदति। अत एव यतः इत्येवं रूपेण सर्वनाम शब्देन उपपादनं भवति। प्रसिद्धस्यैव खलु यत् तत् इत्येवं रूपेण उपपादनं भवति। अतः स्पष्टयन्ति यत्र पश्यतु पङ्क्तिम् इह पश्यतु यतः इति श्रुतिः उभयविषया नाम निमित्त उपादानविषया। कथमिति चेत् यतो वा इमानि इति प्रसिद्धवन्निर्देशात्। यतो वा इमानि इत्येवं इमानि च भूतानि यतः इत्येवं रूपेण प्रसिद्धवन्निर्देशात्। प्रसिद्धिः कुत्र? प्रसिद्धिश्च उभयविषयत्वा उभयविषयत्वात् प्रसिद्धिश्च उभयविषयः वर्तते। कुत्र प्रसिद्धिः अस्ति? यज्ञ तद्वाक्य उद्धरते सदेव सौम्येदमग्रासीत् एकमेवाद्वितीयं तदैक्षत बहुस्यां प्रजायेय इति। तत्तेजोऽसृजत अहं बहुभवेयम् इत्येवं रूपेण सङ्कल्पं कृत्वा तत् तेजः असृजत। यत् तत्तेजोऽसृजत इत्यत्र सदेव इदमग्रे एकमेव आसीत् इत्युपादानतां प्रतिपाद्य सदेव आसीत् एकमेव आसीत् अद्वितीयमासीत् सदेव तदेव बहु भवति। अतः तदेव उपादानकारणम्, अन्यत् किमपि नास्ति, तस्मादेव भवति। अद्वितीयम् एकमेव आसीत् तस्मात् सृष्टिः इति चेत् तदेव खलु परिणतं भवेत्। अतः प्रतिपाद्य अद्वितीयम् इति वदति। अन्यः कश्चित् नासीत्, अन्यः कोऽपि अधिष्ठाता नासीत्। तन्तूनां तन्तुभ्यः वस्त्रसृष्टेः प्राक् अन्यः कश्चित् अस्य अधिष्ठाता आसीत्, सः कुविन्दः। मृत्तिकायाः अवस्थितेः प्राक् नाम घटस्य अवस्थितेः प्राक् मृत्तिकया सह अपरः अधिष्ठाता आसीत्, सः एते कुम्भकारः। परन्तु अत्र एकमेव अद्वितीयमासीत्, अन्यः अधिष्ठाता एव नास्ति। अतः शब्दप्रयोगः एव तत्र श्रुतौ अद्वितीयम् अग्रे एकमेव आसीत् इत्येवं रूपेण भवति। अतः तत्र स्पष्टयन्ति अद्वितीयमासीत् इति अधिष्ठान्त्र अधिष्ठात्रन्तरनिवारणात् अन्यः अधिष्ठाता अधिष्ठान्त अधिष्ठात्रन्तरम् अधिष्ठात्रन्तरस्य निवारणं करोति न इति। कथम्? अद्वितीयम् इत्यनेन, न द्वितीयः, द्वितीयः नासीदेव। अतः अधिष्ठात्रन्तरनिवारणात् सच्छब्दवाच्यं ब्रह्मैव सदेव इत्यत्र सच्छब्दवाच्यं ब्रह्मैव निमित्तं
उपादानंच तदेव निमित्तं तदेव उपादानं इति विज्ञायते। सदेव इति कथनेन तदेव उपादानं इति स्पष्टं, तदेव निमित्तं कारणं इत्येतत् स्पष्टं, तदेव उपादानं इति स्पष्टं। अद्वितीयं इति कथनेन अधिष्ठात्यंतर निवारणात् तदेव निमित्तं उपादानमपि निमित्तमपि इति स्पष्टं भवति इति ज्ञायते। एवं रूपेण यः यत् प्रसिद्धम् उपादानं निमित्तत्वञ्च तदेव अत्र यतः अस्य जगतः उत्पत्तिः नाम उत्पत्तिकारणं नाम उपादानकारणं निमित्तकारणञ्च यत् तत् ब्रह्म इत्यर्थः। तथा च तदैक्षतबहुस्यां प्रजायेया इति आत्मनः एव विचित्रस्थिरत्रसरूपेण बहुभवनं संकल्प्य तथैव सृष्टि सृष्टिवचनाच्च स्पष्टयति उपादानत्वं कथम् इति। तत् सच्छब्दवाच्यम् ऐक्षत इच्छापूर्वकसङ्कल्पम् अकुरुत किमिति बहुस्यां प्रजायेया इति आत्मनः एव बहुभवनसङ्कल्पम्। बहुभवनसङ्कल्पम् इति चेत् कीदृशं बहुभवनं? प्रपञ्चरूपेण बहुभवनं। प्रपञ्चे किमस्ति? चिदस्ति अचिदस्ति। चिदि अपि वैचित्र्यं वर्तते अचिदि अपि वैचित्र्यं वर्तते। अतः विचित्र चिदचिद्रूपेण अतः स्पष्टयन्ति विचित्र स्थिरत्रसरूपेण बहुभवन बहुभवनं संकल्प्य बहुरूपेण भवितुं स्वस्य संकल्पं कृत्वा तथैव सृष्टिः अपि अभवति तथैव सृष्टिः अपि अभूत् इत्येवं रूपेण वचनाच्च। अतः श्रुतावपि यतः इति हेतौ पञ्चमी अत एव हेतोः श्रुतौ अपि यतः इत्येवं रूपेण यतो वा इमानि भूतानि इति यतः इति पञ्चमी विभक्तिः तदपि हेतौ पञ्चमी विभक्तिः इत्यर्थः। स च हेतुः उभयविषयहेतुः इत्यर्थः इति। अत्रैव ब्रह्मणो जगन्निमित्तत्व उपादानत्वञ्च प्रतिपादितमर्थविरोधा अत्रैव ब्रह्मणो जगन्निमित्तत्व उपादानत्वञ्च प्रतिपादितमर्थविरोधात् अस्मान् मायी सृजते विश्वमेतत् इत्यादि विशेषश्रुत्या च आक्षिप्य प्रकृतिश्च प्रतिज्ञादृष्टान्तानुपरोधात् अभिध्योपदेशाच्च साक्षाच्चोभयां नानात् आत्मकृतेः इत्यादिभिः सूत्रैः परिहरिष्यते ननु च। अत्रैव ब्रह्मणो जगन्निमित्तत्वम् उपादानत्वम् एतत् कथं भवति? निमित्तत्वं भवेत् अथवा उपादानत्वं भवेत्? उपादानत्वं निमित्तत्वम् उभयम् एकविषयं कथं भवितुमर्हति? प्रपञ्चे विरोधः कुलालः एव घटो भवितुमर्हति वा? कुविन्दः एव पटो भवितुमर्हति वा? अस्तु कुविन्दाद्विना केवलेन तन्तुना पटः कुविन्देन विना पटः निर्मितो भवति वा? कुलालेन विना केवल मृत्तिकया घटः सृष्टो भवितुमर्हति वा? अतः तद्भिन्नम् एतद्भिन्नमेव खलु लोके अस्ति। एतदाधारेण यत् ब्रह्मणो जगन्निमित्तत्वम् उपादानत्वञ्च प्रतिपादितं यत् तत् अर्थविरोधात् न सङ्गच्छते इति आक्षिप्य तस्य समाधानं वदति। कुत्र? कथम्? श्रुतिस्मृतिवचनादिकम् उपादाय
श्रुतिस्तु दर्शिता यतो वा सदैव सौम्येदमग्र आसीत् एकमेव द्वितीयम् इत्यादिना स्मृतिवचनं तत्रापि गीतावचनं अस्मान् मायी सृजते विश्वमेतत् मायी माया अस्मिन्नस्तीति मायी मायी कः सः भगवान् नारायणः सः मायी एतत् विश्वं विश्वं एतत् सृजते अस्मात् सृजते इति स्पष्टयति मायी अस्मात् एतत् विश्वं सृजते इत्यादि विशेषश्रुत्या च आक्षिप्य अस्मात् इति चेत् प्रकृतिः तदुपादाय इत्यर्थः अस्मात् कारणात् नाम प्रधानात् इत्यर्थः सः भगवान् स्वतः किमपि सृष्ट्यादिकं कर्तुं न शक्नोति प्रकृतिमुपादाय सृष्टिं करोति तर्हि प्रकृतिः उपादानकारणम् सः मायी यो वर्तते सः निमित्तकारणम् उभयं निमित्तम् उपादानञ्च इति तु न भवति खलु यद्यपि भवता उक्तं सदैव सौम्येदमग्रासीदेकमेव अद्वितीयं बहुस्यां प्रजायेय इति तत् ऐक्षता इत्यादिकं तु प्रोक्तं श्रुत्या तु उच्यते श्रुत्यनुगुणत्वेन रूपेण उपपादितमपि परन्तु इतोपि अन्यश्रुतिवचनादिकं स्मृतिवचनादिकम् आलोकयामः चेत् तत्र स्पष्टरूपेण एतदादाय इदं विश्वं सः सृजते इत्येवं रूपेण उपपादनात् प्रकृतिः एव उपादानकारणं सः तु मायी निमित्तकारणम् इति उभयं भिन्नभिन्नमेव खलु भवति इत्यादि वचनादिकम् उपादाय आक्षिप्य तत्कृते परिहारादिकमपि दर्शयति कुत्र अग्रे सूत्रेषु प्रकृतिश्च प्रतिज्ञादृष्टान्तानुपरोधात् अभिध्योपदेशाच्च साक्षाच्च उभयाम्नानात् आत्मकृतेः इत्यादि भिन्न भिन्न सूत्रेषु एतादृशस्य आक्षेपस्य कृतेपि परिहारादिकं दर्शयति प्रकृतिमुपादाय सः करोति इत्येवं रूपेण वदति परन्तु तत्रैव अहं पञ्चमरूपेण अत्र अस्मि एतत् सर्वम् उपादाय करोमि इति वदति चेदपि सः स्वयमेव एवं रूपेणापि भवति इति स्पष्टयति एतादृशसूत्राणाम् आधारेण तत्र परिहारादिकमपि प्रदर्श्यते परिहरिष्यते इति भविष्यत्कालप्रयोगः नाम अग्रे सूत्रेषु एव इत्यर्थः अस्तु तदाक्षेपं तत्समाधानादिकं तु तत्र पश्यामः परन्तु अत्र तत्पूर्वम् एकः आक्षेपः आयाति तदाक्षेपमुपादाय तत्कृते समाधानं द्वाविमौ पुरुषो लोके इत्यादिकम् उपादाय दर्शयति तत् कथमिति आलोकयामः चेत् तदनन्तरम् एतदपि सूत्रानुगुणं प्रोक्तमपि अवगतं भविष्यति ननु च सर्वज्ञं सर्वशक्ति सत्यसङ्कल्पं निरवध्यतया निरस्तसमस्त अपुरुषार्थगन्धं ब्रह्मैव आत्मानं विचित्रचितजिन्मिश्रं जगद्रूपमिदं सर्वमसृजता इति कथमुपपद्यते।
तदेतत् सूत्रकारः स्वयमेव परिचो परिचोद्य परिहरिष्यति अपीतौ तद्वत् प्रसंगात् असमंजसम् इतर व्यपदेशाद्धिताकरणादि दोष प्रसक्तिः इति चोद्यम् परिहारस्तु न तु दृष्टान्तभावात् अधिकं तु भेदनिर्देशादिति च क्षरं त्वविद्या ह्यमृतं तु विद्या विद्या विद्ये ईशते यस्तु सोऽन्यः सकारणं करणाधिपाधिपो न चास्य कश्चिज्जनिता न चाधिपः क्षरं प्रधानमृतम् अमृताक्षरं हरः क्षरात्मानावीशते देव एकः अचिद्वर्गं स्वात्मनो भोग्यत्वेन हरतीति भोक्ता हरः इत्युच्यते द्वाविमौ पुरुषौ लोके क्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तमः पुरुषस्तद्यः यस्मात् क्षरमतीतोऽहम् इत्यादि श्रुतिस्मृतिगणैः प्रत्यगात्मनो ब्रह्मणो भेदेन निर्देशात् परमपुरुषार्थभागिनः प्रत्यगात्मनो अधिकमर्थान्तरभूतं ब्रह्म तच्च प्रत्यगात्मशरीरगतया तदात्मभूतं प्रत्यगात्मनस्तच्छरीरत्वं ब्रह्मणस्तदात्मत्वं च यात्मनि तिष्ठन्नात्मनोऽन्तरोऽयमात्मा न वेद यस्यात्मा शरीरं स एष सर्वभूतान्तरात्मापहतपाप्मा दिव्यो देव एको नारायणः इत्यादि श्रुतिशतसमधिगतम् सशरीरस्य आत्मनः कार्यावस्था प्राप्तावपि गुणदोषव्यवस्थितेः दृष्टान्तभावात् ब्रह्मणि न दोषप्रसक्तिः इति न असामञ्जस्यं वेदान्तवाक्यस्य इति न तु दृष्टान्तभावात् इत्युक्तं दृष्टान्तश्च देवमनुष्यादिशब्दवाच्यस्य सशरीरस्य आत्मनः मनुष्यो बालो युवा स्थविरः इत्यादि नानावस्थाप्राप्तावपि बालत्वयुवत्वस्थविरत्वादयः शरीरगताः दोषाः नात्मानं स्पृशन्ति आत्मगताश्च ज्ञानसुखादयो न शरीरम् इति अतः कार्यावस्थं कारणावस्थञ्च ब्रह्म प्रत्यगात्मशरीरतया तदात्मभूतमिति प्रत्यगात्मवाचिना शब्देन ब्रह्म अभिधाने तच्छब्दसमानासामानाधिकरण्ये च हेतुं वक्तुं निरसनीयं मतद्वयं प्रतिज्ञासिद्धेर्लिङ्गमाश्वरथ्यः उत्क्रमिष्यत एवं भावादित्यगुरुलोमिः इत्युपन्यस्य अवस्थितेरिति काशकृत्स्नः इति हेतुरुक्तः तत्सृष्ट्वा तदेवानुप्राविशत् तदनुप्रविश्य सच्चत्यच्चाभवत् इत्यादिना प्रत्यगात्मनः आत्मतया अवस्थानात् ब्रह्मणः तच्छब्देन अभिधानं तत्सामानाधिकरण्येन व्यपदेशश्च इत्युक्तम् तथा वैषम्यनिर्गुणैर्गुण्ये तथा च नात्मा श्रुतेः पूर्ति श्रीभाषि में कुलो ननु च इति चोद्यम परिहारस्तु न तु दृष्टांत भावात् सर्वज्ञं सर्वशक्ति सत्यसंकल्पं निरवद्यतया निरस्त समस्त पुरुषार्थगंधं ब्रह्मैव आत्मानं विचित्र चिदचिन्मिष्टं जगद्रूपमिदं सर्वमसृजता इति कथमुपपद्यते ब्रह्मैव आत्मानं असृजता इति कथमुपपद्यते इति प्रश्नः यतोहि सः परमपुरुषः अस्मात् प्रधानात् विश्वमेतत् सृजते इति वचनमस्ति नाम
अभिन्न निमित्तोपादानं ब्रह्म भवितुं नार्हति इति आक्षेप्तु आशय। एकमेव उपादानं एकमेव परं ब्रह्म निमित्तञ्च न भवितुम् अर्हति। यतो हि तत् परं ब्रह्म सर्वशक्तं सर्वज्ञं सर्वस्मात् परं तत् एवं रूपेण भवति वा, तत् तन्तुरूपेण भवति वा, तत् मद्रूपेण भवति वा, न भवितुमर्हति। अतः स्पष्टयति पूर्वपक्षिणाम् आशयं, तत् तत्कृते अवध्यस्य प्रसङ्गः एव नास्ति, तत् निरवध्यं निर्गतम् अवध्यं यस्मात् तत् निरवध्यम्। अवध्यम् इति चेत् दुःखं निहीनता, अवध्यता एव नास्ति खलु तस्मिन्। निरवध्यं परं ब्रह्म निरस्त समस्त अपुरुषार्थ गंधम तत् तत् परं ब्रह्म हेय प्रत्यनीकं नाम हेय प्रतिभटं हेयः अपुरुषार्थ अपुरुषार्थस्य गंधोपि नास्ति। अपुरुषार्थो नाम दोषः, दोषगन्धोपि नास्ति, दोषगन्धोपि निरस्तः। दोषः निरस्तः इति न, दोषगन्धोपि निरस्तं तस्मिन् परं ब्रह्मणि, तदेव परं ब्रह्म, तदेव प्रपञ्चरूपेण भवति इति चेत् मद्रूपेण भवद्रूपेण तद्रूपेण निहीनशुनकादिरूपेण अपि भवति इति चेत् अपुरुषार्थसम्बन्धः आगतः खलु। अतः पूर्वपक्षी सुदृढम् उपपादयति निरस्तनिखिल अपुरुषार्थगन्धं परं ब्रह्म स्वयमेव बहु भवति इत्येतत् कथमङ्गीकर्तुं शक्यते? पश्यतु इत्याक इति ब्रह्मैव आत्मानं चिदचिद् चिदचिद् मिश्रं विचित्र चिदचिन् मिश्रं जगद्रूपमिदं सर्वमसृजता। तादृशं परं ब्रह्म जगद्रूपमिदं सर्वं स्वामेव असृजता बहु अकुरुता इति कथमुपपद्यते? तदेतत् सूत्रकारः स्वयमेव परिचोद्य परिहरिष्यति। सूत्रकारः अपि एतद्विषये विद्यमानम् आशङ्कादिकम् उत्थापयति, चोदन प्रेरण प्रेरयति इत्यर्थः। परिचोद्य परिहरिष्यति किमिति अपीतौ तद्वत् प्रसंगार्थसमञ्जसम् इतरव्यपदेशाद्धिताकरणादिदोषप्रसक्तिः। अपीतिः अपि तस्मिन्नेव भवति, लयः अपि परमपुरुषे एव। पुनः अस्य लयः इति चेत् दोषदूषितस्य अस्य लयः इति चेत् तस्मिन् एतस्य सम्बन्धः तत्रैव अभूत्। एवञ्च एतस्मिन् परमपुरुषे एतादृशस्य प्रपञ्चस्य पूर्णरूपेण सम्बन्धः इति चेत् प्रपञ्चगताः दोषाः तत्र भवन्ति। तथापि हिताकरणादि हितं न करोति यदि यदि परमपुरुषः एव स्वयं बहु भवति, तर्हि हितमेव कुर्यात्, अहितं किमर्थं करोति अस्मत्कृते?
वयम् अन्ततो गत्वा अनन्तरं अस्मत् कर्मानुगुणम् इत्येवं रूपेण तु समाधानादिकं पश्यामः, परन्तु स्वयमेव बहु भवति इति चेत् तदानीम् एतस्मिन् परे ब्रह्मणि अस्मद् विषये पूर्णरूपेण कृपा नास्ति, अतः हितं न करोति सः, तत्तादृशदोषादिकं तस्मिन् सम्भवति इति स्वयमेव सूत्रकारः आक्षिप्य परिहरिष्यति, परिहारं दर्शयति। परिहारस्तु कुत्र? न तु दृष्टान्तभावात् अधिकं तु भेदनिर्देशात् इति च क्षरं त्वविद्या ह्यमृतं तु विद्या विद्या विद्ये वीशते यस्तु सोऽन्यः सकारणं करणाधिपाधिपः न चास्य कश्चिज्जनिता न चाधिपः। क्षरं प्रधानम् अमृताक्षरं हरः क्षराक्षरौ ईशते देव एकः। तत्र पश्यतु एषः परमपुरुषः एतेभ्यः सर्वेभ्यः अधिकः भिन्नः, अधिकं तु भेदनिर्देशः। भेदनिर्देशः कथं भवति? एकस्य कृते क्षरः इति, अपरस्य कृते अक्षरः इति। अमृतं यदे क्षरं तु अविद्या, अमृतं तु विद्या, विद्या विद्ये ईशते, अविद्या क्षरं, विद्या अमृतं अक्षरं। विद्या विद्ययोः द्वयोः नाम कर्मज्ञानयोः द्वयोः नियमनं करोति सः अन्यः, ताभ्यां द्वाभ्यां भिन्नः सः इति ज्ञायते। यः अस्ति सः अन्यः, भिन्नरूपेण उपवादं भेदनिर्देशात्, अधिकं तु भेदनिर्देशात्। यः अन्यः वर्तते सः एव कारणं, सकारणं करणाधिपाधिपो, करणानामपि यः अधिपः वर्तते तस्यापि अधिपः। कारणम् इत्येवं रूपेण किञ्चिदस्ति, तत्कृतेऽपि कारणम्। पटस्य कृते तन्तवः कारणं, तन्तूनां कृते कार्पासः कारणं, कार्पासस्य कृते कार्पाससस्यं कारणं, कार्पाससस्यस्य कृते कार्पासबीजं कारणं, कार्पासबीजस्य कृतेऽपि यत् कारणं तत् परं ब्रह्म। करणानामपि यः अधिपः वर्तते तस्यापि अयम् अधिपः इत्यर्थः, करणाधिपाधिपः इत्येवं रूपेण उपपादयति। किञ्च न चास्य कश्चित् जनिता न च अधिपः इत्यपि स्पष्टयति। करणाधिपाधिपः यो वर्तते तत्कृते अन्यः जनिता नास्ति, अन्यः अधिपः अपि नास्ति, अन्यः कश्चिदपि नास्ति इति तस्य कारणान्तरनिषेधः अपि कृतः। तत्तादृशः सः परमकारणरूपः इति भेदेन अधिकरूपेण च निर्देशः अपि कृतः। तत्र क्षरं किम्, अक्षरं किम्, क्षराक्षरयोः नियामकः कः तदपि स्पष्टयति। क्षरं प्रधानं प्रकृतिः,
अमृतम अक्षरम हरह क्षरात्मानाव ईशते देवयेकः अमृतम अक्षरम हरह नाम जीवः सः भोग्यजातं सर्वमपि स्वस्य भोगस्य कृते हरत् तदेव करोति अचिद्वर्गं सर्वमपि हरति मत्कृते एतदपि अपेक्षितम् एतदपि अपेक्षितम् तत्स्पष्टयति अचिद्वर्गं स्वस्य स्वात्मनो भोग्यत्वेन रूपेण हरतीति हरः कः भोक्ता जीवः सः तस्य कृते नाशो नास्ति अतः सः अक्षरः अक्षरः अयं हरः इत्येवं रूपेण उच्यमानः भवति हरतीति हरः हरण्य हरणे हरणं करोति सर्वं नयति एतत् वस्त्रम् उपलब्धं चेत् तन्मत्कृते एतत् उपनेत्रं लब्धं चेत् तन्मत्कृते यत्किमपि जगति तदे उपलब्धं तत्सर्वं मत्कृते अपेक्षितम् एवं रूपेण हरति भोग्यजातं सर्वमपि क्षरात्मानौ द्वौ अपि हरौ क्षरहरौ अपि क्षराक्षरौ यः ईशते अनयोः द्वयोः अपि नियमनं यः करोति सः ईश्वरः इति स्पष्टयति सः ईश्वरः सः देवः सः एकः क्षरस्य क्षरः इति अचित्पदार्थः अक्षरम् इति अयं हरः जीवः तयोः द्वयोः अपि ईशते नियमनं करोति यः सः देवः एकः इत्यनेन स्पष्टरूपेण तस्य भिन्नरूपेण उपपादनात् तज्ज्ञायते तद्विषये इतोपि वचनादिकमस्ति तदपि दर्शयति द्वाविमौ पुरुषौ लोके क्षरश्चाक्षर एव च क्षरस्सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते गीतावचनम् द्वौ पुरुषौ एकः अक्षरः अपरः अक्षरः क्षरः अचित्पदार्थः अक्षरम् इत्यनेन यः अयं कूटस्थः वर्तते जीवः सः एव उच्यते एताभ्यां द्वाभ्याम् अन्यः सः कः सः उत्तमः पुरुषस्त्वन्यः उत्तमः पुरुषस्तु एताभ्यां द्वाभ्यां क्षराक्षराभ्याम् अन्यः भिन्नः अधिकः सः एव परमात्मा इत्येवं रूपेण श्रुतिस्मृत्यादिषु उदाहृतः सः परमात्मा कथम् आप्नोतीति आत्मा कथमाप्नोति आप्नव्याप्तौ सर्वं व्याप्य तिष्ठति यो लोकत्रयमाविश्य विभर्त्यव्यय ईश्वरः परमात्मा इत्येवं रूपेण योऽयम् उदाहृतः सः परिपूर्णं प्रपञ्चम् आसमन्तात् व्याप्य तिष्ठति व्याप्य केवलं स्वयमवस्थितो भवति इति न तत् स्पष्टयन्ति अत्र बिभर्ति इत्येवं रूपेण लोकत्रयं परिपूर्णरूपेण व्याप्य तस्य लोकत्रयस्य प्रपञ्चस्य धारणं करोति बिभर्ति सर्वदा बिभर्ति पूर्वमपि धरन्नासीत् इदानीमपि धरते अग्रेपि
सार्वकालिकरूपेण तस्य भरणं करोति अतः सः अव्ययः तस्य व्ययो नास्ति स एव ईश्वर शब्दवाच्यः इति क्षराक्षराभ्याम् अधिकरूपेण भिन्नरूपेण अयम् ईश्वरः स्पष्टरूपेण तत्र उपपादितः श्रुत्यादिषु स्मृत्यादिषु अतः तत्तादृश अचिद्गत दोषानां प्रसक्तिः तस्मिन् परमपुरुषे न भवति सः सर्वदा एव निरवद्यः निरस्त निखिल समस्त दोष गंधः एव यस्मात् क्षरमतीतोऽहम् अक्षरादपि ज्योत्तमः अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः सर्वं संस्कृतम् बोधापि स्वतः एव भवति अहम् यतः अक्षरम् अतीतः अक्षरादपि अतीतः प्रधानादतीतः प्रधानात् सर्वथा भिन्नः अक्षरात् एतस्मात् जीवादपि सर्वथा भिन्नः अधिकः अत एव अहम् परमात्मा अत एव अहम् सर्वं व्याप्य बिभर्मि सर्वस्यापि भरणं करोमि यस्मादहं क्षरमतीतः अक्षरादपि च उत्तमः अत एव हेतोः अस्मिन् लोके जनानां मध्ये वेदे श्रुत्यादिषु शास्त्रेष्वपि सर्वत्रापि उत्तमः इति प्रथितः नाम पुरुषोत्तमः इत्येवं रूपेण प्रसिद्धः प्रथितः प्रसिद्धः इति सर्वथा एताभ्यां द्वाभ्यां भिन्नत्वेन रूपेण अधिकरूपेणैव अयम् ईश्वरः परमात्मा सर्वत्रापि उपपादितः अतः इत्यादि श्रुतिस्मृतिगणैः प्रत्यगात्मनो ब्रह्मणो भेदेन निर्देशात् प्रत्यगात्मापेक्षयापि अयं परमपुरुषः परं ब्रह्म भिन्नः इत्येवं रूपेण भेदनिर्देशात् अधिकः परमपुरुषार्थभागिनः प्रत्यगात्मनः अधिकम् अर्थान्तरभूतं ब्रह्म प्रत्यगात्मनः अपेक्षयापि इदं परं ब्रह्म अधिकं न केवलम् अधिकम् अधिकत्वादेव हेतोः तस्माद् भिन्नमपि अन्यः अर्थः अर्थान्तरम् इदं परं ब्रह्म अर्थान्तरभूतम् प्रत्यगात्मा एव परं ब्रह्म न भवति तस्माद् भिन्नमेव इदम् तच्च परं ब्रह्म नाम प्रत्यगात्मापेक्षया प्रधानापेक्षया अपि सर्वथा भिन्नरूपेण विद्यमानम् इदं परं ब्रह्म प्रत्यगात्मशरीरगतया तदात्मभूतम् प्रत्यगात्मानमेव शरीररूपेण उपादाय वर्तते यतोहि तत्रापि व्याप्य वर्तते बिभर्त्यव्यय ईश्वरः लोकत्रयमाविश्य बिभर्ति इत्युक्तम् लोकत्रये एषः प्रत्यगात्मापि एकः अन्यतमः तमपि व्याप्य तिष्ठति तस्मिन्नपि अन्तः बहिश्च व्याप्य वर्तते तदात्मतयापि अवतिष्ठते तस्मिन् आत्मतया वर्तते इति चेत्
तम शरीर रूपेण उपादाय वर्तते परम ब्रह्म। अतः प्रत्यगात्म शरीरगतया तदात्म भूतम् प्रत्यगात्मनः तच्छरीरत्वं ब्रह्मणः तदात्मत्वं च। प्रत्यगात्मा शरीरं भवति, ब्रह्म तु तादृशस्य प्रत्यगात्मनः आत्मा भवति। तदेव उपपादनं तत्र बृहदारण्यकोपनिषदि कृतं, अन्तर्यामि ब्राह्मणे कृतं, य आत्मनि तिष्ठन् आत्मनोऽन्तरः आत्मनि तिष्ठति, आत्मनः अन्तः तिष्ठति, आत्मनः अन्तः सः वर्तते इति आत्मा न जानाति। यम् आत्मा न वेद, यस्य परमपुरुष परमब्रह्मणः कृते आत्मा शरीरं भवति। आत्मा इति जीवः, यस्य आत्मा शरीरं, स ते आत्मा, स एव ते तव अपि आत्मा, सते आत्मा, स एव अन्तर्यामी तव आत्मा, स एव अमृतशब्दवाच्यः इति उपनिषदि श्रुतिः। सर्वथा प्रत्यगात्मापेक्षया भिन्नम् अधिकम्, परन्तु तादृश प्रत्यगात्मनः कृते अपि आत्मरूपेण वर्तते, तादृशम् आत्मा प्रत्यगात्मानमपि शरीररूपेण उपादाय वर्तते। शरीररूपेण उपादाय वर्तते तर्हि शरीरगतदोषानाम् अत्र प्रसक्तिरस्ति वा शरीरिणी इति चेत् तन्नास्ति। तत् कथं नास्ति? तदपि उपपादयति अग्रे। एष तत् कथं तत्कृते शरीर अपरमपि श्रुतिवाक्यमुद्धृत्य एष सर्वभूतान्तरात्मा अपहदपात्मा दिव्यो देवः एकः नारायणः एषः परमात्मा सर्वेषां भूतानाम् अन्तरात्मा सर्वभूतान्तरात्मा सर्वेषां भूतानाम् अन्तरात्मा। परन्तु तस्मिन् पाप्म नास्ति। पाप्म नाम पापं, पापम् अपगतम्, अपहतं पाप्म यस्मात् सः अपहतपाप्म, सम्यग् रूपेण हतं, दूरे गतं, नाम पापलेशोऽपि नास्ति, पापलेशगन्धोऽपि नास्ति, एवं रूपेण विद्यमानं तत् परं ब्रह्म नारायणशब्दवाच्यं तत् सर्वभूतान्तरात्मा अपहतपाप्म दिव्यः देवः सः एकः सः एव नारायणः इत्येवं रूपेण स्पष्ट इति श्रुतिः। अतः चिदचिद्भ्यां सर्वथा भिन्नः ईश्वरः चिदचिदुभयमपि शरीररूपेण उपादाय वर्तते। शरीररूपेण उपादाय वर्तते चेदपि चिदचिद्गतदोषसम्बन्धः तस्मिन् नास्ति। कथं नास्ति? अहम् एतादृशं पाञ्चभौतिकं शरीरम् उपादाय वर्ते, परन्तु एतस्मिन् शरीरे बाल्यं भवति, यौवनं भवति, स्थाविरं भवति, रोगरुजिनादिकं व्याध्यादिकं सर्वं भवति। आत्मनि भवति वा? आत्मा तु शुद्धः। यद्यपि एतस्मिन् शरीरे एव एतत् सुखदुःखादिकं भोक्तुम् अत्र भवति, परन्तु बाल्ययौवनस्थाविरव्याध्यादिदोषाः यथा जीवात्मनि न भवन्ति, तथा जीवात्मानमपि शरीररूपेण उपादाय यः अन्तर्यामिरूपेण वर्तते परमात्मा, तस्मिन् जीवगतपाप्मदोषाः अपि सम्बन्धः दोषसम्बन्धः अपि न भवति। एतदेव पाञ्चभौतिकं शरीरम्, एतस्मिन्नेव पाञ्चभौतिके शरीरे जीवः अस्ति, तज्जीवे अपि अन्तर्यामिरूपेण परमात्मा वर्तते। अतः तस्मिन् परमात्मनि एतत् पाञ्चभौतिकदेहगत
बाल्य यौवन स्थाविरादि विकाराः अपि न भवन्ति, यथा जीवात्मनि न भवन्ति तथा तथैव जीवात्मनि विद्यमान दोषाः अपि सुख दुःखादयः अपि परमात्मनि न भवन्ति। अतः तद्दर्शयति, अतः अयम् निरवध्यः, अतः अयम् परमात्मा सर्वं व्याप्य वर्तते चेदपि अधिकः। तस्मै सशरीरस् इत्यादि श्रुति शत समधिगतं तत् अन्तर्यामीयशः इत्येवं रूपेण सर्वं रूपेण सशरीरस्य आत्मनः कार्यावस्था प्राप्तावपि, सशरीरः भवति आत्मा जीव परमात्मा कार्यावस्थां प्राप्नोति नाम प्रपञ्चरूपेण भवति कार्यावस्था प्राप्तावपि गुणदोषव्यवस्थितेः दृष्टान्तभावात् ब्रह्मणि न दोषप्रसक्तिः न तु दोषः ब्रह्मणि कुतः दृष्टान्तभावात्। दृष्टान्तं पश्यतु, कोऽयं दृष्टान्तः? पाञ्चभौतिकदेहमुपादाय जीवः अस्ति, पाञ्चभौतिकदेहगताः बाल्ययौवनस्थाविरादयः जीवात्मनि न भवन्ति, तद्वत् जीवगतदोषाः जीवान्तर्यामिणि परमात्मनि न भवन्ति। तदेव उक्तं न तु दृष्टान्तभावादित्यनेन, तदेव तत्र परिहारः दर्शितः। ब्रह्मसूत्रकारः एव व्यासः महर्षिः भगवान् विष्णोः अपर अवताररूपेण विद्यमानः सः एतस्य आक्षेपम् अपि उद्धृत्य समाधानमपि प्रादर्शयत्। न तु दृष्टान्तभावात् इत्युक्तं दृष्टान्तश्च कः? देवमनुष्यादिशब्दवाच्यस्य सशरीरस्य आत्मनः। देवमनुष्यादिशब्दवाच्यः यः वर्तते सशरीरः आत्मा यशः, तत्र मनुष्यः बालो युवा स्थविरः इति नानावस्थाप्राप्तिं नानावस्थाप्राप्तौ अपि नानावस्थां प्राप्नोति एषः जीवः, प्राप्तौ अपि बालत्वयुवत्वस्थविरत्वादयः कुत्र भवन्ति? शरीरे एव भवन्ति, पाञ्चभौतिके शरीरे। शरीरगताः दोषाः न आत्मानं स्पृशन्ति न जीवात्मानं स्पृशन्ति। आत्मगताश्च ज्ञानसुखादयः न शरीरम्। आत्मनि तु ज्ञानसुखादिकमस्ति, तत् ज्ञानसुखादिकम् आत्मनि शरीरे भवति वा? न भवति। अतः कार्यावस्थं कारणावस्थं च ब्रह्म प्रत्यगात्मशरीरतया, कार्यावस्थायां कारणावस्थायामपि ब्रह्मैव वर्तते, कारणावस्थायामपि चिदचिच्छरीरं सूक्ष्मरूपं, कार्यावस्थायां चिदचिच्छरीरं परन्तु स्थूलरूपं प्रपञ्चरूपेण वर्तते, विचित्रस्थिरत्रसरूपेण वर्तते। पश्यन्तु अत्र कार्यावस्थं कारणावस्थं च ब्रह्म प्रत्यगात्मशरीरतया तदात्मभूतमपि, कारणावस्थायां कार्यावस्थायामपि प्रत्यगात्मनः प्रत्यगात्मानमेव शरीरमुपादाय शरीररूपेण उपादाय भवति, नाम तदात्मतया भवति, तदात्मभूतमिति प्रत्यगात्मवाचिना शब्देन तदात्मभूतम्। अतः प्रत्यगात्मवाचिना शब्देन कः उच्यते? स एव उच्यते यः आत्मा, प्रत्यगात्मनः अपि आत्मा। यथा एतस्य शरीरस्य आत्मा अयम्, अतः रामप्रियः, अतः तच्छब्देनैव एतत् शरीरस्य अभिधानं भवति। एवं प्रत्यगात्मवाचिना शब्द प्रत्यगात्मनः अपि आत्मा सः परमात्मा। अतः एतत् पाञ्चभौतिकदेहस्य देहान्तर्यामि जीवस्य यत् यः वाचकः शब्दः भवति सः परमात्मनः एव वाचकः शब्दः भवति, नाम मुख्या वृत्तिः परमपुरुषस्यैव।
जीवात्मनः अपि वृत्तिः गौणवृत्तिः एतस्य पाञ्चभौतिकस्य देहस्य तु वृत्तिः सर्वथा गौणवृत्तिः अतः तदेव उच्यते कार्यावस्थञ्च प्रत्यगात्मशरीरतया तदात्मभूतमिति प्रत्यगात्मवाचिना शब्देन ब्रह्म अभिधीयते तच्छब्दसामानाधिकरण्ये च हेतुं वक्तुं निरसनीयं मतद्वयम् अरे तत्सामानाधिकरण्ये च हेतुं वक्तुं नाम जीव सामानाधिकरण्यं समानवाचकैः शब्दैः तदेव उच्यते इति तत्र हेतुं कारणं वक्तुं तत्र निरसनीयं मतद्वयम् आश्मरथ्यमतम् औडुलोमिमतम् प्रतिज्ञासिद्धेर्लिङ्गमाश्मरथ्यः उत्क्रमिष्यत एवं भावादित्यौडुलोमिः इति उपन्यस्य अवस्थितेरिति काशकृत्स्नः इति हेतुरुक्तः तत्र श्रुतौ एव एतेषां त्रयाणामपि मतम् उद्धृत्य तत्र उपपादनं कृतम् लिङ्गं नाम हेतुः आश्मरथ्यः किं वदति प्रतिज्ञासिद्धेः इति अत एव एवं रूपेण प्रतिज्ञा क्रियते औडुलोमिः आचार्यः सः उत्क्रमणस्य आधारम् उपादाय उपपादयति उत्क्रमिष्यत एवं भावादित्यौडुलोमिः इति अनन्तरं काशकृत्स्नः वक्ति अवस्थितेः इति अवस्थानमपि तस्यैव परमपुरुषस्यैव कस्मिन् एतस्मिन्नपि अतः एतेन शब्देन स एव वाच्यः कः वाच्यः परमपुरुषः एव वाच्यः प्रत्यगात्मशब्देनापि वाच्यः स एव इति तदपि उपपाद्य पश्यामः चेत् अनन्तरं श्रुतिवाक्यं पश्यन्तु सः सृष्टिं करोति तत् सृष्ट्वा तदेवानुप्राविशत् तदनुप्रविश्य सच्च त्यच्चाभवत् परमात्मा एव वक्ति सः सृष्टिं करोति सृष्ट्वा तस्य अन्तःप्रवेशं करोति अन्तः प्रविश्य तत्स्वरूपः स्वयं भवति सच्छब्दवाच्यः त्यच्छब्दवाच्यः अपि स एव भवति यत् लोके निरूपितम् अनिरूपितं सर्वमपि तदेव भवति निरुक्तञ्च निरुक्तञ्च निलयनञ्च निलयनञ्च सर्वम् अपि तदेव सच्छब्दवाच्यं सत्यमेव अभवत् इति तत्तद्वाचकैः अपि शब्दैः उच्यमानः स एव अन्तर्यामी व्याप्य विद्यमानः नियामकः एव भवति इति स्पष्टं करोति उपपादयति तद्वाचकैः शब्दैः अपि तस्यैव उपपादनं किमर्थमिति चेत् एवं रूपेण विद्यमानत्वात् तत्स्वरूपः एव स एव भवति तच्छरीरः सः भवति अहं जीवः एतस्मिन् जन्मनि एतत् पाञ्चभौतिकं देहम् उपादाय आगतवान् पूर्वजन्मनि अन्यं किमपि एकं शरीरम् उपादाय आसम् तदानीं तद्रूपेण आसम् इदानीम् एतद्रूपेण अस्मि सर्वरूपेणापि स एव वर्तते यतोहि सर्वस्यापि अन्तर्यामी नियामकः आत्मा स एव सर्वशरीरः स एव अत एव स्वयं प्रविश्य तत्तत्स्वरूपो भूत्वा तत्तद्वाचकोऽपि भूत्वा तत्तद् निलयन अनिलयन सत्य असत्य त्यत् सर्वस्वरूपः स एव भवति इति श्रुतिरेव निगदति निरुक्तञ्च अनिरुक्तञ्च निलयनञ्च अनिलयनञ्च सत्यञ्च अनृतञ्च सत्यमभवत् लोके सत्यरूपेण यद्वर्तते तदपि सत् तत्स्वरूप एव भवति
अनृतम् इत्येवं रूपेण यद्वर्तते तदपि सत्यरूपेणैव भवति, नाम परमात्मस्वरूपरूपेणैव भवति, तद्वाचकेनैव भवति इत्यर्थः। नाम तदात्मकः एव भवति इत्यर्थः। इत्यादिना प्रत्यगात्मनः आत्मतया अवस्थानात् ब्रह्मणः तच्छब्देन अभिधानं तत्सामानाधिकरण्येन व्यपदेशश्च उक्तः। अतः ब्रह्म तत्तच्छब्देन अभिधीयमानोऽपि भवति, तत्समानाधिकरणः अपि भवति, नाम तत्समानविभक्तिकः अपि भवति इत्यर्थः इति स्पष्टरूपेण तत्र उपपादनादपि ज्ञायते। तथा पुनः अपि तत्र आक्षेपादिकम् उद्धृत्य समाधानपुरस्सरमेव सूत्रकारः दर्शयति इत्येतत् अपि अभिधाय परमपुरुषस्य जगत्सृष्टिस्थितिलय उभयकारणत्वं कीदृशं भवति इति दर्शयति। तत् अग्रिमे वर्गे आलोकयामः। किञ्चित् विस्तृतं भाष्यं वर्तते अत्र, अतः प्रायः दिनद्वयं भवेत्, पश्यामः।